तान्नादहजातवेदो लक्ष्मीमनोगामिनीं यस्याभ्रण्यं विन्दे लिङ्गाविश्वं पुरुषानहम् ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै श्रीमहालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्मी इदम् अश्वपूर्वां प्रथमज्ञा भक्तिराधप्रबोधिनीं श्रियं देवीं पक्वये श्रीर्मादेवी तुषदाम् ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालय प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहो पक्वये श्रियम् ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्मी इदम् ॐ चन्द्रां प्रभासां युष्माद्वलन्तीं श्रियं लोके देवचित्रावतारां तां पद्मिनीं शरणमः प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै श्रीमहालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्मी इदम् आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्थो वृक्षोऽथ बिल्वः तस्य फलानि तपसानुबन्धमाजान्तराष्ट्रवाक्या लक्ष्मी ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। उपैतुमां देवतगः केभ्यश्चमनिनाथः प्रादुर्भूतोऽस्तिराष्ट्रेऽस्मदीर्घवृद्धिन्द्राग्ने स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्मी इदम् गन्धद्वारान्तराधर्षां ज्येष्ठालक्ष्मीर्नाशयाम्यहम् अभोदिवसवृद्धिं सर्वान् नृणमेकः स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्मी इदम् गन्धद्वारान्तराधर्षां नित्यपुष्टाङ्गरीषणीं ईश्वरीं सर्वभूतानां तामिहो पक्वये श्रियम् ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्मी इदम् मनसत्कामाकोतिं वाचस्सत्यमशीमहे सोणां रूपमन्नस्य महेश्वरेश्वरेतांशः ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यै इदम् कर्दमेण प्रजा भूतामि सम्भवकर्तवा श्रियं वासे मे कुले मातरं पद्ममालिनीम् ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रसोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्या इदम् ॐ आवस्तजन्तु स्निग्धानि सिद्धेदवसमे गृहे देवीं मातरं श्रियं वासे मे कुले ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि
ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदोस्त्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यायिदम् आर्द्रां पुष्करिणीं पुष्टिं स्वर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावः। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदोत्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यायिदम् आर्द्रां यत्करिणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदोत्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यायिदम् तामावहजातवेदो लक्ष्मीमणवगामिनीं यस्यां हिरण्यं प्रभोदङ्गावो आर्द्रां यत्करिणीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदोत्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यायिदम् तामावहजातवेदो लक्ष्मीमणवगामिनीं यस्यां हिरण्यं प्रभोदङ्गावो दास्योष्मान् विन्देयं पुरुषाणाम्। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदोत्यै महालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यायिदम् ॐ पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायिताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्ता। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदोत्यै महालक्ष्मी नमः। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। महालक्ष्म्यायिदम् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीद सकलसौभाग्यं जगत्प्रदोत्यै श्रीमहालक्ष्मी नमः। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च